हरि बोलो, हरि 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 हरि बोलो। समर्प्रभा निर्विघ्नं कुरु मे देवं सर्वकार्येषु सर्वदा। अतः पञ्चदशाध्याय मूलमर्धशाखामश्वत्थप्रभुरङ्गयं छन्दांसि यस्य पर्णानि यस्तवेदि सवेदवि अदुर्चार्यप्रसुदाजस्य शाखा गुणा प्रभुता विषया प्रमाणा अधश्च मूलानि विसन्ततानि कर्माणि बन्धीनि मनुष्यलोके न रूपमसेय तथोपलभ्यते नाथ न चार्दिन न सम्प्रतिष्ठा सुविरूढमूलं वसन्तशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गितव्यं यस्मिन् गता निवर्तन्ते भूयः तमेव चाद्य पुरुषं प्रपद्ये यथा प्रकृते प्रसुता पुराणी निर्माणमोहजितसङ्गदोषाध्यात्मं नित्याभिनिभूतकामा वन्दे विमुक्ते सुखदुःखसङ्गे गच्छन्त मूढापदमन्यन्त न तद्वासयते सूर्या न शशाङ्कनपावकः रसनन्दानमेव च अधिष्ठाय मनश्चाय ईशयानुपसेवते क्रामन्तं स्थितं वा विज्ञानं वैज्ञानिकम् हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। सर्वस्य चापदे सन्निविष्टमनस्मृतिज्ञानमपोहनं च वेदे च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविद्धेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थाक्षर उच्यते उत्तमा पुरुषस्तन्या परमात्मा यदावृतम् जो लोकत्रयमादिश्यं व्ययश्वरः तस्मादक्षरमतोऽपि अपि चोत्तमः आतोऽस्मि लोके च वेदेश्च प्रथितः पुरुषोत्तमः जो मामेव सम्मूढो जानाति पुरुषोत्तमः सर्वं विभजन्ते मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्धा बुद्धिमानं स्यात् कृतकृतश्च भारत ॐ तस्दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगसंपञ्चदशाध्याय कृष्णाय वासुदेवाय हरये परमात्मने हारं भुजगेन्द्रहारं हृदयारविन्दे जय जगन्नाथ जय जय जगन्नाथ हे ठाकुरे संसार कल्याण करिथान्तु हे मणिमा जय महाप्रभु।